महालक्ष्मी देवताभ्यो नमः। प्रार्थना समर्पयामि। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। गुरुवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्री दक्षिणामूर्तये नमः। चरणारविन्दाभ्या नमः। श्री विश्वकर्मदेवताभ्यो नमः। मनसा विप्रसं प्रार्थना समर्पयामि। अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तं उपास्महे। ओम नमस्तदसे नमस्तदसस्मदये नमस्तकीनां पुरो तद्देभ्यो आचार्येभ्यो नमः। वन्दे श्री विश्वकर्माणि अपस्तर्पन्तु देवभूता ये भूता भूमिसंस्थिताः ये भूता विद्यगत्तारत्ते रश्यन्तु शिवाग्नयाम् अपक्रामन्तु भूताद्यः सर्वेषु चराचरः। इति शावविरोधेन पूजा कर्म समारभेत ब्रह्म कर्म समारभेत प्रकृत्या तथा लोकाचासनम् इति आसनं धृत्वा भूदेव ब्रह्मरूपस्य कर्मं सुस्थिरो भवाम् इति दीपं प्रज्वाल्य दीपेन अरते पापं संध्यादीपो नमोऽस्तुते। दीप महालक्ष्मी देवताभ्यो नमः। ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। आपो ज्योतिर्सोमृतं ब्रह्म भूर्भुवस्सुः। ओम शुभे शोभने मुहूर्ते विश्वकर्मणाग्नेय प्रवर्तमानेऽस्याम् अद्य ब्रह्मणः द्वितीयप्रहारे श्वेतवरः कल्पे वैवस्थितमन्वन्तरे कलियुगे प्रथमपादे भरतवर्षे भरतखण्डे मेरुदक्षिणदिग्भागे श्रीशैलस्य ईशान्य प्रदेशे कृष्णासागरी मध्य प्रदेशे बुडबाग्राम्यास्यां क्षेमां स्थैर्यां विजयां वीर्यां अभयां आयुः ऐश्वर्यादिं अभिवृद्ध्यर्थं धर्मां अर्थां काम्यां मोक्षाख्यां चतुर्विधां फलपुरुषास्ते सूर्यः वच्चरन्तमनवते मडया आनसस्ति अमृतं वै प्राणुतामावः प्राणानि नेतास्तनोपहित स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् निधिभावीनां श्री विराटिष्टकमदेवताभ्यो नमः। बिम्बे सस्यां सर्वाभीष्टबलप्रदो त्वां प्राणप्रतिष्ठापना ध्यानं समर्पयामि आवाहयामि सुवर्णकर्तरत्नसिंहासनं समर्पयामि। पादयोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे शुद्धाचरणं समर्पयामि स्तवयामि श्री विश्वकर्मदेवताभ्यो नमः। शुद्धोदकस्नानं समर्पयामि अभिवस्त्रा सुवसना च धीरस्सूदकपूयमानः अभिचन्द्रावर्चरिण्यामिति नोदेव सोमः वस्त्रैक्यं समर्पयामि तदा भवे वस्त्रार्थे अक्षिदान् समर्पयामि आभरणार्थे अक्षिदान् समर्पयामि अलङ्करणार्थे अक्षिदान् समर्पयामि परिमलगन्धान् धारयामि गन्धद्वारान्तरां दर्शयामि नित्यपुष्टाङ्करीषिणीं ईश्वरी गन्धर्वभूतानं ताविरोपक्वये स्त्रियं श्रीगन्धं समर्पयामि आयनेते परायणे दुर्वारोहन्ति पुष्पणे रुदाक्षपुण्डरीकाणि समुद्रस्य गृहायिमे गन्धस्तोपरि अलङ्करणार्थे अक्षिदान् समर्पयामि हरिद्राजं समर्पयामि कुङ्कुमसिन्दूरं समर्पयामि पुष्पैः पूजयामि माल्यासुगन्धिरिच्यमत्यानि मयप्रभां मयार्तानि पूजार्थं पुष्पाणि पुष्पैः पूजयामि योपां पुष्पं वेदां पुष्पवान् प्रजावान् पशुभान् भवति चन्द्रभावा अपां पुष्पं पुष्पवान् प्रजावान् पशुभान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेदाम् आयतनवान् भवति आपो वै अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पच्छन्यो वा अपामायतनम् आयतनवान् भवति यः पच्छन्यस्यायतनं वेद आयतनवान् भवति आपो वै पच्छन्यस्यायतनम्
आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो न अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो अप्सनाभं प्रतिष्ठितां वेद प्रत्येपतिष्ठतिः तपो राजाधिराजाय प्रदयसायने तपो वयं वै ईशवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै ईशवो ददातु कुबेराय वैश्रवणाय महाराजाय नमः विराट विश्वकर्मदेवताभ्यो नमः वेदोक्तमन्त्रपुष्पं समर्पयामि धूपमाग्रापयामि ओम वनस्पति भवेति नानागन्धैर्संहितः आग्नेये सर्वदेवानां धूपो यमृतगच्छता धूपमाग्रापयामि दशाङ्गं दुर्गलं धूपो सुगन्धिं च मनोहरं कपिलाकृतसंयुक्तं धूपो यमृतगच्छता धूपमाग्रापयामि ओम भूर्भुवस्वः तस्तवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम यानाय स्वाहा दानाय स्वाहा सपानाय स्वाहा ओम ब्रह्मणे स्वाहा ब्रह्मणे आत्मामृतत्तमाय श्री विराट विश्वकर्मदेवताभ्यो नमः इत्रस्ताविद कदलीफलसहितां पंचफलनैवेद्य समर्पयामि नालीकल्पनैवेद्य समर्पयामि मध्ये मध्ये स्वादुदकं समर्पयामि अमृतापिदानसीम् उत्तरापोषण समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि पुनराचरणं समर्पयामि पुगीफलतां समर्पयामि हिरण्यगर्भाय नमः सुवर्णदिव्यमन्त्रपुष्पदक्षिणताम्बूलं समर्पयामि ओम यो वैतां ब्रह्मणो वेदमृतीनामुदां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुर्कीर्तिं प्रधान्ततो साङ्ग्रहण्ये सदा जगते इवागं जलदाः सङ्गृह्णानीते द्वादशमासाः भक्तैरचना भवति द्वादशमासाः संवत्सरभीवा वहन्ति ॐ जीववते पूज्यभीवा वहन्ते चित्तानक्षत्रं भवति चित्तर्मा एतत्कर्म यदश्च देव समृद्धिः विराजं समर्पयामि विराजनानन्तरम् आचमनं समर्पयामि आचमनानन्तरं परिमलपत्रपुष्पाणि समर्पयामि मनसा विष्णुसंप्रार्थना समर्पयामि रक्षां धारयामि बोलो श्री विराट विश्वकर्मदेवता की जय विराट विश्वकर्मदेवता की जय बोलो विराट विश्वकर्मदेवता की शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं समदनयनं योगिवृत्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं कायेन वाचा मनसेन्द्रिया वा बुद्ध्यात्मना प्रकृते स्वभावत करोमि सकलं परस्मै नारायणायेति समर्पयामि।